वायव्यानि च मे भूतपृष्ठमादमीयतम आग्नेयतरं मे विद्धानं च मे जुषाश्च मे सतश्च मे क्रोधश्च मे स्वधाश्च मे वृद्धश्च मे स्वगाकारश्च मे अग्निश्च मे कश्च मे हेतश्च मे सूर्यश्च मे प्राणश्च मे श्वेतश्च मे पृथिवीश्च मे दिदिश्च मे दिदिश्च मे चौश्च मे सक्रवलिङ्गयोश्च मे यज्ञेन कल्पन्तामृक्त मे सामश्च मे सोमश्च मे यजश्च मे दीक्षाश्च मे जपश्च मृतं च मे वृतं च मे प्राणो यज्ञेन कपदां भानो यज्ञेन कपदां व्यानो यज्ञेन कपदां चक्षुर्यज्ञेन कपदां श्रोत्रं यज्ञेन कपदां मनो यज्ञेन कल्पदां वाक् यज्ञेन कल्पदाम् आत्मा यज्ञेन कल्पदां यज्ञो यज्ञेन कल्पदाम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे सहस्रश्च मे चौद मे द्वादश च मे षोडश च मे त्रिंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे सप्तविंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रथमश्च विजश्च चतुश्च।